दुल्हे राजा मंडप में उपस्थित है। संजय भाई और माधवी बहन को अनुरोध है कि पूजा के लिए आप मंडप में पधारें। आइए शांति सूक्त का हम पाठ करें। हरे ओम आनो भद्राः कृतभोजन्तु विश्वतो दभ्रासो अपरितास उद्भेदाः देवानो जथा सदमिद्वृधे असन्नप्रायुः रक्षितारो दिवे दिवे देवानां भद्रा सुमतिर्जूयतां देवानाघुसतिरभिनो निवर्तताम् देवानाघुसख्यामुपसे दिमावयं देवान आयुः प्रदिरन्तु जीवसे तान् पूर्वयानि वेद भूमहे वयं भगं मित्रमदिभिर्दक्षमश्रीधम् अर्चमाणं वरुणो सोममसवेना सरस्वतीना सुभगामयस्करत तन्नो पातो मयो भुवातो भे खजन्तन्माता पृथिवी तत्पिता द्यौः तद्ग्रावाणः सोमसुतो मयो भुवस्तरसवीना श्रेणोतन्तिष्ण्याजुवम् तमीशान जगतस्तस्तु खसपतिं धियं जिन्वमवसे भूमहे वयं ऊहानो जथा वेदसामसद्वृद्धे रक्षिता पायुरदब्धाः स्वस्तये स्वस्ति न इन्द्रो वृहस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु कृष्णीमातरः सुभञ्जावानो विदधे गोजगमयः अग्निजिह्वामनवः सूररक्षसो विश्वे नो देवा अवसागमन्येह भद्रं कर्णेभिः शृणुयामदेवा भद्रं पश्येमाक्षभिर्जत्राः स्थिरैरङ्गैस्तुष्टुभः पुंसस्तनु निर्व्यसेमहि देवहितं जदायुः शतमिन्नो शरदो अन्ति देवा जत्रानश्चक्रा जरसन्तनूनां पुत्रासो जत्रा पितरो भवन्ति मानो मध्यारीरिकता युर्गन्तोः अदे
पृथिव्योरदितिरन्तरिक्षमदितिर्माता स पिता स पुत्राः विश्वे देवा अदितिः पञ्चजना अदितिर्जातमदितिर्जनित्वम् द्यौः शान्तिरन्तरिक्षो शान्तिः पृथिवी शान्तिरापः शान्तिरोपधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगो शान्तिः शान्तिरेव शान्तिः क्षमा शान्तिरेधि जतो यतः शमीः ततो नो अभयं कुरु शन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः विश्वानि देव सवितर्दुरिता निपराशुभ यद्भद्रन्तन्न अशुभ हरे ओम। आइए हम सभी अब लक्ष्मी नारायण की पूजा में सम्मिलित होंगे। मंगलम भगवान विष्णु मंगलम गरुड़ध्वज मंगलम पुंडरीकाक्ष मंगलाय तनो हरे। त्रिरापतनम ओम केशवाय नमः स्वाहा ओम नारायणाय नमः स्वाहा ओम माधवाय नमः स्वाहा गोविंदाय नमः यस्तं ओम स्वस्ति न इंद्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्पशो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। काण्डात् काण्डात् प्ररोहन्ति परुखः परुखस्वरि एवानो दूर्वे प्रतनुसहस्रेण सतेन च यदा वदनन्दाक्षायणा हिरण्यघोषतानीकाय सुमनस्यमानाः तन्मादनामि शतशारदाय मञ्जरदृष्टिर्यथा सम्माथ देवता नमस्कारः। जो देव જે દેવતાઓના નામ આવે એમને બે હાથ જોડી નમસ્કાર કરવાના। સૌપ્રથમ શ્રીમન મહાગણાધિપતયે નમઃ, ઈષ્ટ દેવતાભ્યો નમઃ, કુલ દેવતાભ્યો નમઃ, ગ્રામ દેવતાભ્યો નમઃ, વાસ્તુ દેવતાભ્યો નમઃ, વાણી હિરણ્યગર્ભાભ્યામ નમઃ, મા મહેશ્વરાભ્યામ નમઃ, સચી પુરંદરાભ્યામ નમઃ, માતૃ પિતૃ ગુરુચરણ કમલેભ્યો नमः, सर्वेभ्यो देवेभ्यो नमः, सर्वेभ्यो ब्राह्मणेभ्यो नमः। एतत्कर्म प्रधान लक्ष्मी नारायणाभ्यां नमः। पुण्यं पुण्याहं दीर्घमायुरस्ति भवन्तो ब्रुवन्तु। पुण्यं पुण्याहं दीर्घमायुः।
હસ્તે પુષ્પમ ગૃહીત્વા સુમુખશ્ચૈકદन्तશ્ચ કપિલો ગજકર્ણકઃ લંબોદરશ્ચ વિકટો વિઘ્નનાશો વિનાયકઃ ધૂમ્રકેતુર્ગણાધ્યક્ષો બાલચંદ્રો ગજાનન દ્વાદશૈતાनि નામાनि યઃ પઠે શૃણુયાદપી વિદ્યારંભે વિવાહે ચ પ્રવેશે નિર્ગમે તથા સંગ્રામે સંકટે ચૈવ વિઘ્નસ્તસ્ય ન જાયતે શુક્લાંબરધરં દેવં શશિવર્ણં ચતુર્ભુજં પ્રસન્નવદनं ધ્યાયેत् સર્વવિઘ્નોપશાन्तયે સર્વમંગલમાંગલ્યે શિવે સર્વાર્થસાધિકે શરણ્યે ત્ર્યંબકે ગૌરી નારાયણે નમોસ્તુતે સર્વદાં સર્વકાર્યેષુ નાસ્તિ તેષાં મંગલં યેષાં હૃદયસ્થો ભગવાન મંગલાયતનો હરિ દેવલગ્નમ સુસિરં તદેવ તારાબલં ચંદ્રબલં તદેવ યાબલં દેવબલં તદેવ લક્ષ્મીપતે યુગં સ્મરામિ લાભસ્તેષાં જયસ્તેષાં કુતસ્તેષાં પરાજયઃ ईशानित्यैवरस्यामोदरयस्तो जनार्दन વિનાયકં ગુરું ભાનું બ્રહ્મ વિષ્ણુ મહેશ્વરા सरस्वतीं प्रणम्यादो सर्वकार्यार्थसिद्धये સર્વકાર્યાર્થસિદ્ધયે सर्वकार्यार्थसिद्धये પૂર્વોસ્વ ગણપત્યાદિ સર્વદેવી દેવેભ્યો નમો નમઃ સર્વોપચારાર્થે ગંધાક્ષત પુષ્પાણિ समर्पयामि हस्ते जलमादाय त्रिवारं विष्णुस्मरणं ત્રણ વખત ભગવાન વિષ્ણુનું મનમાં સ્મરણ રહી જાય. ઓમ વિષ્ણવે નમઃ, ઓમ વિષ્ણવે નમઃ, ઓમ વિષ્ણવે નમઃ, ઓમ વિષ્ણુ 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 શ્રીમદ્ભગવતો મહાપુરુષસ્ય વિષ્ણુરાજ્ઞયા પ્રવર્તમાનસ્ય અદ્ય બ્રહ્મણો દ્વિતીય પરાર્ધે શ્રી શ્વેતવારાહકલ્પે સપ્તમે વૈવસ્વતમન્વંતરે अष्टाविंशतितमे कलियुगे कलिप्रथमचरणे भूर्लोके भारतवर्षे जम्बूद्वीपे आर्यावर्तान्तर्गतः सौराष्ट्रप्रदेशे गौमत्याः पश्चिमदिग्भागे द्वारिकापुरी क्षेत्रान्तर्गत सुदामापुरी क्षेत्रे पोरबन्दर ग्राममध्ये षष्ट्यधिकद्विसहस्राब्दे वर्षे अमुकायने उत्तरायणे ग्रीष्मऋतौ शुक्लपक्षे ज्येष्ठमासे द्वादश्यां तिथौ बृहस्पतिवासरान्वितायां यथा यथं राशिस्थानसितेषु सत्सु एवं ग्रहगुणविशेषेण विशिष्टायां शुभ पुण्यतिथौ. अपने गोत्र का नाम स्मरण कीजिए मन में. काश्यप गोत्रोत्पन्नः सपरिवारयुक्तो यजमानो अहम्. ओम मम आत्मनः श्रुति स्मृति पुराणोक्त वेदोक्त शास्त्रोक्त फल प्राप्त्यर्थं प्राप्त लक्ष्म्याः चिरकाल संरक्षणार्थं सकलमनैप्सित कामना संसिद्ध्यर्थं लोके सभायां राजद्वारे व्यापारे सर्वत्र यश विजय कीर्ति लाभ आदि प्राप्त्यर्थं इह जन्मनि जन्मान्तरे वा सकल दुरितोपशमनार्थं मम सभार्यस्य सपुत्रस्य सबान्धवस्य अखिल कुटुम्ब सहितस्य समस्त भय व्याधि जरा वीरा मृत्यु परिहार द्वारा धर्म अर्थ काम मोक्ष चतुर्विध पुरुषार्थ सिद्ध्यर्थम अद्य
भारद्वाज गोत्रायाः विधिनाम्याः कन्यायाः भर्त्रा सह धर्मो प्रजोत्पादन गृह्य परिग्रह धर्माचरणेषु अधिकार सिद्धि द्वारा श्री परमेश्वर प्रीत्यर्थम ब्रह्म विवाह विधिना विवाह रूपम संस्कारम अहं करिष्ये तन्मे मनः शिव संकल्पमस्तु अस्मे जलमादाय तत्रादोदिग्रक्षणं कलशार्चनं दीपपूजनं सूर्यपूजनं शङ्खघण्टार्चनं गणपति पूजन लक्ष्मी नारायण पूजनमहं करिष्ये वामहस्ते गौरसर्षपान् गृहीत्वा ओम अपसर्पन्तु ते भूता ये भूता भूमि संस्थिता ये भूता विघ्नकर्तारस्ते यस्यन्तो शिवाज्ञया अपक्रामन्तु भूतानि पिशाचा सर्वतो दिशं सर्वेषां विरोधेन पूजा कर्म समारभे कर्म समारभेते ते मन्त्रे सर्वे दिक्षु विकिरेत् वामपादेन भूमिं त्रिवारं ताडयेत् नेत्रोदकस्पर्शः। दक्षिण दिशा में भैरव जी को नमस्कार कीजिए। देवराज सेव्यमान पावनाग्रि पंकजं पालयत् सत्रमेन्दु शेखरं कृपाकरं नारदादि योगी वृंद वंदितं दिगंबरं काशिकापुरादिनाथ काल भैरवं भजे काशिकापुरादिनाथ काल भैरवं भजे भानुकोटिभास्वरं भवाब्धितारकं परं नीलकण्ठमीप्सितार्थदायकं त्रिलोचनं कालकालमम्बुजाक्षमक्षशूलमक्षरं काशिकापुरादिनाथ काल भैरवं भजे काशिकापुरादिनाथ काल भैरवं भजे। भूर्भुवस्व दक्षिणे भैरवाय नमः प्रार्थना पूर्वक नमस्कारान् समर्पयामि। उत्तर दिशा में हनुमान जी महाराज ने स्मरण करी जाइए। मनोजवं मारुततुल्य वेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। ओम भूर्भुवस्वः उत्तरे हनुमते नमः प्रार्थना पूर्वक नमस्कारान् समर्पयामि। ततः स्ववामभागे अक्षतपुञ्जोपरि कलशस्थापनम्। ओम तत्वाजामि ब्रह्मणा वन्दमानो सदा शास्त्रे जजमानो हविर्भिः अहेडमानो वरुणे अबोध्युरुषको समान आयु प्रमोखी। ओम पूर्वस्वस्मिन् कलशे वर्णं शान्तं सपरिवारं सायुधं सशक्तिकम् आवाहयामि स्थापयामि। ओम नो ज्योतिर्जुखदामाजस्य बृहस्पतिर्जग्नमिमन्तनो ध्वनिशंशग्नको सनिमन्दधातु विश्वे देवा सायमा जयन्तामो प्रतिष्ठा। पूर्वस्वर्णाय नमः वर्णसु प्रतिष्ठितो वरदो भवतः। पूर्वे ऋग्वेदाय नमः ऋग्वेदं पूजयामि। दक्षिणे यजुर्वेदाय नमः पूजयामि। पश्चिमे सामवेदाय नमः वेदं पूजयामि। उत्तरे अथर्ववेदाय नमः अथर्ववेदं पूजयामि। समध्य पांवतये वरुणाय नमः वरुणं संपूजयामि। तदा नामिक्याकलशं सृष्ट्वाभिमन्त्रयेत्। कलशस्य मुखे विष्णु कंठे रुद्र समाश्रितं मूले तत्र स्थितो ब्रह्मा मध्ये मातृगणास्मृता। कुक्षौ तु शाकरा सर्वे सप्तद्वीपावसुन्दरा ऋग्वेदो यजुर्वेद सामवेदो अथर्वण गङ्गे च यमुने चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलेऽस्मिन् सन्निधिं कुरु। ब्रह्माण्डोदरतीर्थानि हरे स्पृष्टानि तेरमे तेन सत्येन मे देव तीर्थं देहि दिवाकर। तीर्थं देहि
दिवाकरं कुसुमुद्रया सूर्यमण्डला सर्वाणि तीर्थानावाह्य वम इति धेनुमुद्रया अमृतकृत्य इति कवचेन अवगुण्ठ्य मत्स्यमुद्रामाच्छाद्य वम वरुणाय नमः इति मूलमन्त्रेण अभिमन्त्रये नमः वं वरुणाय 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 नमः तस्मादुदकादुदकं गृहीत्वा पूजाद्रव्याणि सम्प्रोक्षेत अपवित्र पवित्रो वा सर्वावस्थां गतोऽपि वा स्मरे पुण्डरीकाक्षं सर्वाभ्यन्तरशुचि पवित्रं पवित्रं सुपवित्रमस्तु हस्ते गन्धाक्षतपुष्पं गृहीत्वा ॐ चन्द्रमा मनसो चक्षुः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणसमुखादग्निरजायत बोधिपदेवरूपस्त्वं कर्मसाक्षी यावत्कर्मसमाप्तिः स्यात् तावदत्र स्थिरो भव। पूर्वस्वदीपस्थदेवताभ्यो नमः गन्धाक्षतपुष्पं समर्पयामि। हस्ते गन्धाक्षतपुष्पं गृहीत्वा ओमाकृष्णेन रजसा वर्तमानो निवेशयन्नमृतं मर्यं च हिरण्येन सविता रजेना देवो जातिभुवनानि पश्यन् पूर्वस्वसवित्रे सूर्यनारायणाय नमः सर्वोपचारार्थय गन्धाक्षतपुष्पाणि समर्पयामि नमस्करोमि ध्येयः सदा सवितृमण्डलमध्यवर्ती नारायणं सरसिजासनसन्निविष्टः केयूरवान् मकरकुण्डलो किरीटे हरिहिरण्मयवपुर्धशङ्खचक्रः ॐ भूर्भुवस्वसवित्रे सूर्यनारायणाय नमः प्रार्थनापूर्वक नमस्कारान् समर्पयामि। शङ्खपूजनं त्वं पुरा सागरोत्पन्नो विष्णुना विधृतकरे नमितः सर्वदेश पाञ्चजन्य नमोऽस्तुते पाञ्चजन्याय विद्महे पावमानाय धीमहि तन्नो शङ्खः प्रचोदयात् शङ्खदेवताभ्यो नमः प्रार्थनापूर्वक नमस्कारान् समर्पयामि। यागमार्थं तु देवानां गमनार्थं तु रक्षसा घण्टानादं प्रकुर्वीतं पश्चात् घण्टां प्रपूजये भूर्भुवस्व घण्टास्थाय वरुडाय नमः प्रार्थनापूर्वक नमस्कारान् समर्पयामि। हस्ते गन्धाक्षतपुष्पं गृहीत्वा ॐ पितृभ्यः स्वधायिभ्यः स्वधा नमः पितामहेभ्यः स्वधायिभ्यः स्वधा नमः पितामहेभ्यः स्वधायिभ्यः स्वधा नमः क्षण्णपितरोमि मदन्नपितरोति त्रिमन्नपितरः पितरः संसर्वम् प्रार्थना गन्धाक्षतपुष्पं समर्पयामि। हस्ते गन्धाक्षतपुष्पं गृहीत्वा ॐ गणानान्त्वा गणपतिं हवामहे प्रियाणान्त्वा प्रियपतिं हवामहे निधीनान्त्वा निधिपतिं हवामहे वशो मम आहमजानि गर्भजमात्मजासि गर्भजम् ॐ भूर्भुवस्व सिद्धिबुद्धिसहित श्रीमन्महागणाधिपतये नमः गन्धाक्षतपुष्पं समर्पयामि। प्रार्थयेत जय गणेश जय गणेश जय गणेश पाहि मम श्री गणेश श्री गणेश श्री गणेश रक्ष मां जय गणेश जय गणेश जय गणेश पाहि मम श्री गणेश श्री गणेश श्री गणेश रक्ष मां जय गणेश जय गणेश जय गणेश पाहि मां श्री गणेश श्री गणेश श्री गणेश रक्ष मां जय गणेश जय गणेश जय गणेश पाहि मां श्री गणेश श्री गणेश श्री गणेश रक्ष मां उदाहरत मोदकं सदा विमुक्त साधकं कलाधरावतं सकं विलासि लोकरक्षकम् नायकैकनायकं विनाशिते भदैरकं नताशुभासुनाशकं नमामि ते विनाशकम्
શ્રી ગણેશ રક્ષ મામ. જય ગણેશ પાહિ મામ. શ્રી ગણેશ રક્ષ મામ. ઓમ ભૂર્ભુવસ્સુઃ શ્રી સિદ્ધિ બુદ્ધિ સહિત શ્રીમન મહાગણાધિપતયે નમઃ. પ્રાર્થના પૂર્વક નમસ્કારાन् સમર્પયામિ. હસ્તે ગંધાક્ષત પુષ્પં ગૃહીત્વા ઓમ વિષ્ણોરરાટમસि વિષ્ણોઃ સ્નપ્રેસ્થો વિષ્ણોઃ સ્યુરસि વિષ્ણોર્ધ્રુવોऽસि વૈષ્ણવમસि વિષ્ણવે ત્વા. ભૂર્ભુવસ્સુઃ લક્ષ્મીનારાયણાભ્યાં નમઃ. ગંધાક્ષત પુષ્પં સમર્પયામિ. પ્રાર્થયેત. व्रजैकमण्डनं समस्तपापखण्डनं सभक्तचित्तरञ्जनं सदेवनन्दनन्दनं सुखेशगोचमस्तकं सुनादवेणुहस्तकम् अनङ्गरङ्गसागरं नमामि कृष्णनागरम्. मनोजगर्वमोचनं विशाललोललोचनं विधूतगोपशोचनं नमामि पद्मलोचनं. करारविन्दभूधरं स्मितावलोकसुन्दरं महेन्द्रमानधारणं नमामि कृष्णवारणं. नमामि कृष्णवारणं. नमामि कृष्णवारणम्. ઓમ ભૂર્ભુવસ્સુઃ લક્ષ્મીનારાયણાભ્યાં નમઃ. પ્રાર્થના પૂર્વક નમસ્કારાन् સમર્પયામિ. હસ્તે ગંધાક્ષત પુષ્પં ગૃહીત્વા આપણા કુળદેવીને યાદ કરી જઈએ. ઓમ અંબે અંબિકેમ્બાલિકે નમાનયતિ કશ્ચન સત્યસકઃ सूर्यकान्ताम्बेलवासिनी ભૂર્ભુવસ્સુઃ કુલદેવતાયે નમઃ. ગંધાક્ષત પુષ્પાણિ समर्पयामि. પ્રાર્થયેત. हरिगिरिनन्दिनि नन्दितमेदिनि विश्वविनोदिनि नन्दिनुते गिरिवरविन्द्यशिरोदिनि वासिनि विष्णुविलासिनि जयश्रीसुते भगवति सिद्धिकण्ठकुटुम्बिनि भूरि कुटुम्बिनि भूरि कृते जय जय हे महिषासुरमर्दिनि रम्यकपर्दिनि शैलसुते मारण्यकपर्दिनि शैलसुते सुरवरवर्षिणि दुर्गरदर्शिणि दुर्मुखमर्षिणि हर्षरते त्रिभुवनपोषिणि शङ्करतोषिणि कल्पसमोषिणि घोषरते तनुजनिरोषिणि दुर्मतिरोषिणि दुर्मतिरोषिणि सिन्धुसुते जय जय हे महिषासुरमर्दिनि रम्यकपर्दिनि शैलसुते मारण्यकपर्दिनि शैलसुते मारण्यकपर्दिनि शैलसुते. ઓમ ભૂર્ભુવસ્સુઃ આત્મનુકુલદેવતાયે નમઃ. પ્રાર્થના પૂર્વક નમસ્કારાन् समर्पयामि. હસ્તે ગંધાક્ષત પુષ્પં ગૃહીત્વા ઉમામહેશ્વરં ધ્યાયેત. ઓમ નમઃ શિવાય शम्भवाय च मयो भवाय च नमः. शङ्कराय च महेश्वराय च नमः. शिवाय च शिवतराय च. ભૂર્ભુવસ્સુઃ ઉમામહેશ્વરાભ્યાં નમઃ. ગંધાક્ષત પુષ્પાणि समर्पयामि. दो हाथ जोड़ करके नमस्कार कीजिएगा. नमामि समीशान निर्वाण रूपं व्यापकं ब्रह्मवेद स्वरूपं निर्गुणं निर्विकल्पं निरीहं चिदाभासमाभासवासं भजेऽहं. निराकारमोङ्कारमूलं तुरीयं गिराज्ञानगोपेतमीशं गिरीशं करालं महाकालकालं कृपालं गुणागार संसारपरं नतोऽहं. नमामि शमीशान निर्वाणरूपं विधिव्यापकं ब्रह्मवेदस्वरूपं निर्गुणं निर्विकल्पं चिदाभासमाभासवासं भजेऽहं. चिदाभासमाभासवासं भजेऽहं. ઓમ ભૂર્ભુવસ્સુઃ ઉમામહેશ્વરાભ્યાં નમઃ. પ્રાર્થના
પૂર્વક નમસ્કારા સમર્પયામિ. यहाँ पर हम जो विधि कर रहे हैं वो वैदिक ससंगीत विधि है, म्यूजिकल रिचुअल। यहाँ पर हम लोग ये कर रहे हैं श्री सांदीपनी विद्या निकेतन के सब ऋषि कुमारों द्वारा ये विधि हो रही है। भावेश और विधि के शुभ लग्न यहाँ पर है। हमने देखा होगा कि म्यूजिक इवेंट तो होती ही है, लेकिन यहाँ पर जो हमारे ऋषि कुमार केतन मेहता एंड टीम के द्वारा जो विधि होने वाली है, आपने देखा होगा कि साथ में हम संगीत भी ले रहे हैं, पुराण के श्लोक भी ले रहे हैं और वेद के मंत्रों के द्वारा। और तीसरी बात, हमारी जो परंपरा है, वेद और शास्त्र के साथ जो हमारी परंपरा है, हमारे प्राचीन गीत, वो भी हम लेंगे। तो ये तीनों साथ लेकर हम यहाँ पे विधि करेंगे। सब लोग हमारे साथ जुड़े हैं, इसकी प्रसन्नता है। तो आइए आगे की विधि हम संपन्न करें। हस्ते गन्धाक्षतपुष्पं गृहीत्वा ओम इदं विष्णुर्विचक्रमे त्रेधानि दधे पदं समूढस्य पाकुसुरे स्वाहा। पूर्वस्वलक्ष्मीनारायणाभ्यां आवाहनार्थे गन्धाक्षतपुष्पं समर्पयामि। आसनम् ओम पुरुष एवेदखुं सर्वं जदभूतं च भाव्यम् उतामृतशेषाणो जजन्येनातिरोहति। लक्ष्मीनारायणाभ्यां आसनार्थे पुष्पं समर्पयामि। पाद्यजलं एतावानस्य महिमातो ज्यायांश्च पूर्वः पादोस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि। ओम पूर्वस्वलक्ष्मीनारायणाभ्यां पादयोः पाद्यं समर्पयामि। अर्घ्यं लक्ष्मीनारायणाभ्यां हस्तयोः अर्घ्यं समर्पयामि। खाम्बुजे आचमनीयं ततो विराडजायत विराजो अधिपूर्वः भूमिमतो पुरः। लक्ष्मीनारायणाभ्यां मुखे आचमनीयं समर्पयामि। सर्वाङ्गे स्नानम् ओम तस्माद्यज्ञात् सर्वभूताः संवृतं बृहदाज्यं पशुंश्चक्रे वायव्यानारण्याग्रम्। ओम भूर्भुवस्वः लक्ष्मीनारायणाभ्यां नमः। सर्वाङ्गे स्नान्यं समर्पयामि। अतः स्नानम् सुरगवोद्धवं वीर्यवर्धकं निखिलदेहिनां जीवनप्रदम्। ससरप्रभं फेन संयुतं जनपगृह्यता अर्पितं भय राजगृह्यता अर्पितं भय। ओम भूर्भुवस्वः लक्ष्मीनारायणाभ्यां नमः। पयस्नानं समर्पयामि। पयस्नानान्ते शुद्धोदकस्नानं समर्पयामि। शुचिपय समोद्भूतमोत्प्रदं रजनिवास में स्वादितं शुभं रजतसन्निभं शीततमयं जनपगृह्यता अर्पितं दधे महाराज गृह्यता अर्पितं दधे राज गृह्यता अर्पितं दधे।
लक्ष्मीनारायणाभ्यां नमः दधिस्नानं समर्पयामि दधिस्नानान्ते शुद्धोदकस्नानं शुद्धोदकस्नानान्ते शुद्धजलाचमनीयं समर्पयामि उद्भवः प्रियं क्षीरजोद्भवं सकलदेहां सत्त्ववर्धकम् ओ भूमजसदृशो विष्णुदेवतं जनपगृह्यतामर्पितं कृतं महाराज गृह्यतामर्पितं कृतं मधुलतोद्भव स्वादुमञ्जुलम् मधुकुमक्षिका देवी निर्मितं मधुरतामया गन्धसम्प्रद मधुहतिर्पिता गृह्यता मधु गृह्यता अर्पितं मधु अर्पितम् मदन कामुका विनिर्मिता मधुरतान्विता सर्वपापहा सरस्वतां गता तारकोपमा जनपगृह्यतां शुद्धशर्करा महाराज गृह्यतां शुद्धशर्करा महाराज गृह्यतां शुद्धशर्करा महाराज गृह्यतां शुद्धशर्करा मलयसम्भवं पीतवर्णकं मृगमदायुधं वासितं वरं मुडितसर्पदं पुष्पमान्वितं जनपगृह्यता गन्धमर्पितं गृह्यता गन्धमर्पितम् भूर्भुवस्वलक्ष्मीनारायणाभ्यां वः पञ्चामृतस्नानं समर्पयामि पञ्चामृतस्नानान्ते शुद्धोदकस्नानं शुद्धजलाचमनीयं समर्पयामि गन्धोदकस्नानम् ॐ गन्धर्वस्त्वा विश्वावसु लक्ष्मीनारायणाभ्यां नमः गन्धोदकस्नानं समर्पयामि ॐ अघोषुनाते अघोषो प्रजतां परुभावरु लक्ष्मीनारायणाभ्यां नमः उद्वर्धनस्नानं समर्पयामि यदतीर्थोदकस्नानं गङ्गे च यमुने चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलेऽस्मिन् सन्निधिं कुरु ॐ भूर्भुवस्व लक्ष्मीनारायणाभ्यां नमः तीर्थोदकस्नानं समर्पयामि उदकस्नानान्ते आचमनीयं समर्पयामि नमस्करोमि उत्तरे निर्माल्य विसृज्य हस्तं प्रक्षाल्य पुनः गन्धपुष्पाभ्यां सम्पूज्य अथाभिषेकः ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावह जातवेदो लक्ष्मीमनभगामिनीं यस्यां हिरण्यं विन्देयं कामश्वं पुरुषाणाम् अश्वपूर्वाकृतमध्यामस्तिनाद प्रबोधिनीं श्रियं देवीमुपह्वये श्रीमादेवी जुषतां कांशोस्मितां हिरण्यप्राकारां आर्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामेवोपह्वये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवी जुष्टां तारां तां पद्मिनीं शरणमां पर्वतीय लक्ष्मीर्मेण शतां तां वृणे आदित्यवर्णे तपसोदिजातो वनस्पतिस्थौ वृक्षोद्भिल्वः मायान्तराय शिवाय लक्ष्मी देवस्काकृतिः स मणिना सह प्रादुर्भूतासुराश्रयस्मिन् क्षुप्यपासामलां ज्येष्ठां लक्ष्मीं नाशयाम्यहं भूतिमां सुकृतिं च सर्वाण्यर्णदमे गृहात् मदद्वारां दरादर्शां नित्यपुष्टां करिष्यणि ईश्वरीं सर्वभूतानां तामेव
मनः सकामागोतिं वाचा सत्यमसीमहि पशूनारूपमन्यस्य मयि श्रीश्वेताभ्यशाकर्तमेन प्रजाभूता मयि सम्भवर्तमास्म्यमासे मे कुले मातरं पद्मालिनीम् आपाश्रितसिक्तानि चिक्लितावसमे गृहे आतां पुष्करणीं पुष्टिं पिङ्गलं पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः आर्द्रां यत्कर्णीं यष्टिं सुवर्णाय मालिनीं श्रियां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां जातवेदो लक्ष्मीमन्मगामिनीं यस्यां हिरण्यं प्रभूतं गावोदस्य सान्विध्येयं पुरुषाणां यं सुजे प्रयतो भूत्वा जूयादा च मन्वं सुप्तं पञ्चदशं च श्रीकामः सततं जपे लक्ष्मीनारायणाभ्यां नमः अभिषेकस्नानं समर्पयामि ॐ शुद्धबालः सर्वशुद्धबालो मणिवालश्वेताक्षो ऋणसे रुद्राय परशुवताये कर्णाजावलिप्तारोद्रानभूरूपाः पारजन्याः लक्ष्मीनारायणाभ्यां नमः शुद्धोदकस्नानं समर्पयामि शुद्धवस्त्रेण પ્રમૃજ્ય આવો હવે આપણે વેદના મંત્રો દ્વારા વિધિ કરી, પુરાણોના શ્લોક દ્વારા વિધિ કરી, આપણા સ્તોત્રો દ્વારા હવે એક પ્રાચીન ગુજરાતી લગ્ન ગીત પણ આપણે લઈએ. ગણેશ પાટ બેસાડીએ ભલાની પજે પકવાન સગા સંબંધી તેડીએ જો પૂજ્યા હોય મુરા. ગણેશ પાટ બેસાડીએ ભલાની પજે પકવાન સગા સંબંધી તેડીએ જો પૂજ્યા હોય તે આંગણ પીપળો તેનો ધન્ય થયો અવતાર. તે આંગણ પીપળો તેનો ધન્ય થયો અવતાર. હે સાંજ સવારે પૂજીએ જો પૂજ્ય હોય મોરા. સાંજે સવારે પૂજીએ જો પૂજ્યા હોય મોરા.
વિદેનું નામ માણિક સંભરો પિયો કંકુ છાટી ભૂર્વસ્વઃ લક્ષ્મીનારાયણાભ્યામ વઃ પ્રાર્થનાપૂર્વક નમસ્કારાन् સમર્પયામિ તત્ર ભૂમિં સ્પૃષ્ટ્વા યો પૃથિવી શનૈમં જગ્નં વિમિક્ષતાં મા વિપ્રતાન્નો ભરીમવિઃ સોમેન કૃણોતિ બ્રાહ્મણસ્તતો રાજન પારયામસી ગંધર્વાભરણ સ્વામિન્દ્રસ્ત્વાં બૃહસ્પતિ ત્વામો ભદે સોમો રાજા વિદ્વાન્યક્ષ્માદમુચ્યત ફલિનિર્જા અફલા અપુક્વાજાસ્ત પુક્વિણી રક્તસૂત્રેણ વસ્ત્રેણ વેષ્ટયેત યુવા સુવાસઃ પરિવીતાસાંશ્રેયાન ભવતિ જાયમાના પૂર્ણપાત્રમુપરિન્યસેત ઓમ પૂર્ણાદવિપરાપદસુપૂર્ણપુનરાપદસ્નૈવ વિક્રીણાયકમુર્જનો શતક્રતો પંચપલ્લવક પૂર્વકમ નિગલનમ પરણે ઓમ દશનિકેતા ગોવાર્યકિલા સદસર્વતપૂર્વકમ હિરણ્યગર્ભઃ સમવર્તતાગ્રે ભૂતસ્ય જાતઃ પ્રતિરેક આસીત સદાધાર પ્રતિવિદ્યામુતે માન્યસ્मै દેવાય વિખાવિદેમ દત્વા જામિ બ્રહ્મણા વંદમાનસ્તરા શાસ્તે જજમાનો હવિર્વિહ હેડમાનો વરુણે હવોતિરુષકા સમાનાયો પ્રમોહી ઓમ ભૂર્વસ્વ અસ્મિન કલશે વર્ણમ સાંગમ સપરિવારમ સાયુધમ સશક્તકમ આવાયામિ સ્થાપયામિ વર્ણાય નમઃ વર્ણસુ પ્રતિષ્ઠિતો વરદો ભવત તદવનામિત્યા કલશં સૃષ્ટ્વાभिमन्त्रयेत કલશસ્ય મુખે વિષ્ણુ કંઠે રુદ્ર સમાશ્રિત તત્ર સ્થિતો બ્રહ્મા મધ્યે માતો ગણા સ્મૃતા નમો નમસ્તે સ્ફટિક પ્રભાય સુશ્વેતહારાય સુમંગલાય સુપાર્શ્વસ્તાય શાસનાય જલાધિનાથાય નમો નમસ્તે પાર્શ્વપાણે નમસ્તુભ્યં પદ્મિને જીવનાયક આવતત્ર સ્થિરો ભવ જાનુમંડલઃ કમલમુકુલસદૃશમંજલિં શિરસ્યાધ્યાય દક્ષિણેન પાણિના સ્વર્ણપૂર્ણકલશં ધારયિત્વા વદેત ઓમ ત્રીણિ પદામિ ચક્રમે વિષ્ણુર્ગોપાદાભ્યઃ અતો કર્માણિ ધારયન્ન દીર્ઘાનાગાનયોગિરેસ્તને વિષ્ણુપદાનિ ચ તેનાયુક્તમાણેન પુણ્યમ પુણ્યાહમ દીર્ઘમાયુસ્તિતિ ભવન્તો દીર્ઘમાયુઃ ત્રીણિ પદાવિ ચક્રમે વિષ્ણુગોપાદાભ્યઃ અતો ધર્માણિ ધારયન્ન દીર્ઘાનાગાનયોગિરેસ્તને વિષ્ણુપદાનિ ચ તેનાયુ પ્રમાણેન પુણ્યમ તે દીર્ઘમાયુસ્તિતિ ભવન્તો બ્રુવન્તો તેનાયુ પ્રમાણેન પુણ્યમ પુણ્યાહમ દીર્ઘમાયુઃ ત્રીણિ પદાવિ ચક્રમે વિષ્ણુગોપાદાભ્યઃ અતો ધર્માણિ ધારયન્ન દીર્ઘાનાગાનયોગિરેસ્તને વિષ્ણુપદાનિ ચ તેનાયુ પ્રમાણેન પુણ્યમ પુણ્યાહમ દીર્ઘમાયુસ્તિતિ ભવન્તો બ્રુવન્તો અસ્તુ તેનાયુ પ્રમાણેન પુણ્યમ પુણ્યાહમ દીર્ઘમાયુઃ हे ब्रह्म देवता मह्यम सकुटुम्बिने महाजनान् नमस्कुर्वाणाय आशीर्वचनम् अपेक्षमाणाय मया क्रियमाणस्य मम पुत्र्याः विवाह संस्कार कर्मणः पुण्याहं कल्याणं वृद्धिं स्वस्तिं श्रीः अस्तु इति भवन्तो ब्रुवन्तु अस्तु पुण्याहम् अस्तु पुण्याहम् अस्तु पुण्याहम् अस्तु कल्याणम् अस्तु कल्याणम् अस्तु कल्याणम् कर्मरुद्यताम् कर्मरुद्यताम् आयुष्मते स्वस्ति आयुष्मते स्वस्ति आयुष्मते स्वस्ति अस्तु श्रीः अस्तु श्रीः अस्तु श्रीः ॐ श्रीश्चते लक्ष्मीश्च पत्न्यामहोरात्रे पार्श्वे नक्षत्राणि
रूपमसिनो व्यातं ईशान्यकाणा मुम्बैकाण सर्वलोकमयीकाण ॐ नमस्ते जलमादाय अनेन पुण्याहवाचनेन कर्मागदेवता प्रीयता नमः श्रीलक्ष्मीनारायण भगवान की जय। आगताय विष्णुरूपाय वराय पूजनं मधुपर्गेण अहं करिष्ये। हस्ते जलमादाय पूर्वोक्त देशकालानुसारेण कन्यार्जनं गृहागतं वरं मधुपर्गेणान् हविष्ये। आगमनं पश्चात् કન્યા પધરાવવાનો સમય, કન્યા પધરાવો સાવધાન. કન્યા માતા સાવધાન, સુમુહૂર્તમ સાવધાન, શુભ લગ્ન સાવધાન, મદન ફલ સાવધાન, રત્નદીપક સાવધાન. કન્યા પધરાવો સાવધાન, મંડપ મધ્યે કન્યા પધરાવવાનો સમય. हेरंब सुर पूजितो गुणमयो लंबोदर श्रीयुतः श्रेयसुन्दो गजकर्णको गजमुखो गंभीर में गुणे पुत्र गणेश्वरो हरसुतो गोविंद पूजा कृतो यात्रा विवाह कार्य समये कुर्यात् सदा मंगलम्. श्रीमत्पङ्कजविष्टरो हरिहरो वायुर्महेन्द्रो नला चन्द्रो भास्करमित्रपालवरुण प्रेताधिपा दिग्रहा प्रद्युम्नो नलकूवरो सुरगरो चिन्तामणि स्वामी सतिधर सदावलधर कुर्यात् सदा मंगलम्. कुर्यात् सदा मंगलम्. रामायण में जब माँ सीता मंडप के अंदर प्रवेश करती है, उस समय की जो चौपाई है, आइए उनका हम गान करें. मैया सीता के जैसे गुण कन्या में आए
इसी भावना के साथ मैया सीता तब कैसी लग रही थी? सिय सुंदरता बरनी न जाए, सिय सुंदरता बरनी न जाए, लघुमती बहुत मनोहरताए, लघुमती बहुत मनोहरताए, आवत देखी बरातीन सीता, आवत देखी बरातीन सीता, हे रूप राशि सब भांति पुनीता, रूप राशि सब भांति पुनीता, है सब है मन किए प्रणाम, सब ही मन किए प्रणाम, आ देखी हे राम भय पूरन काम, देखी राम भय पूरन काम, हर से दशरथ सुतन समेता, जय जय गिरिवर राज किशोरी, जय महेश मुख चंद चकोरी, जय जय गिरिवर राज किशोरी, जय महेश मुख चंद चकोरी, जय गजवदन सदानन माता, जगति जननी दामिनी दुर्गाता, जय गजवदन सदानन माता, जगत जननी दामिनी द्युतिगाता, जय जय गिरिवर राज किशोरी, जय महेश मुख चंद्र चकोरी।